शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ओम सरल संस्कृत गीता श्रवणाय सर्वेषां स्वागतम्। इदानीं वयं भगवद्गीतायाः सप्तदशाध्यायं पठामः। सप्तदशाध्यायस्य विषयं जानीमः वयम्। अत्र श्रद्धाविषये अत्र त्रिविधा भवति श्रद्धा इति भगवता पूर्वमुक्तं। त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा इति। अत्र त्रिविधा श्रद्धा कीदृशी भवति इत्युक्ते अस्माकं गुणानामनुसारेण एकस्मिन् पुरुषे सत्त्वगुणस्य आधिक्यं वर्तते, तस्य श्रद्धा अपि सात्विकी श्रद्धा भवति। अन्यस्मिन् मनुष्ये रजोगुणस्य प्राचुर्यं वर्तते, तस्य श्रद्धा अपि राजसी भवति। अन्यस्मिन् मनुष्ये तमोगुणः वर्तते, तमोगुणस्य प्राचुर्यं, तस्य श्रद्धा अपि तामसी श्रद्धा एव भवति इति। तत्र सर्वेषु सर्वेषु विषयेषु आहारस्य विषये वा, यज्ञस्य विषये वा, दानस्य विषये वा, तपसः विषये वा, सर्वेषां विषये अस्माकं श्रद्धा त्रिविधा भवति। अस्माकं श्रद्धा इत्युक्ते मनुष्याः केषाञ्चित् श्रद्धा सात्विकी श्रद्धा भवति, केषाञ्चित् श्रद्धा राजसी भवति, केषाञ्चित् तामसी भवति इति। इदानीं तु प्रप्रथमम् अत्र आहारविषयः स्वीकृतः। अत्यन्तम् अद्य रुचिकरः विषयः अस्माकं रुचिकरः विषयः। आहारस्वीकरणे अपि अस्माकं गुणस्य अनुसारेण गुणानाम् इति वक्तुं शक्नुमः, परन्तु एकस्य गुणस्य प्राचुर्यं वर्तते खलु। अस्माकं गुणानुसारेण एव वयम् आहारस्य चयनमपि कुर्मः इति अत्र विषयः। एकस्मिन्नेव मनुष्ये सर्वे गुणाः भवन्ति। सर्वे इत्युक्ते त्रयः गुणाः अपि भवन्ति खलु। पूर्वमपि अस्माभिः दृष्टं, पृथिव्यां सर्वेषु पदार्थेषु न चदस्ति पृथिव्यां यत् दिवि देवेषु वा पुनः इति कश्चित् श्लोकः अस्माभिः पठितः। तत्र पृथिव्यां यानि यानि वस्तूनि सन्ति तेषु सर्वेषु वस्तुषु तत्र तानि सर्वाणि वस्तूनि अपि त्रयाणां गुणानां समाहारेण एव निर्मितानि इत्येवम्। अस्मासु यथा सत्त्वस्य रजसः तमसस्य रजसस्य तमसस्य किं मेलनं भवति, एवमेव सर्वेषु वस्तुषु एवमेव त्रयाणां गुणानां मेलनं भवति इति। तत्र सम्पूर्णतया न कश्चित् मनुष्यः सत्त्वगुणवान् एव न भवति, कश्चित् रजोगुणवान् एव शतं प्रतिशतं रजोगुणवान् एव न भवति, 100% तमोगुणवान् एव न भवति। एवम् इदानीम् अत्र अस्माभिः आहारस्य विषये द्रष्टव्यम्। आहारस्य विषये अष्टम नवम दश श्लोकाः, तत्र त्रयः श्लोकाः अत्र उक्ताः। श्रीनिवासः पठतु अष्टमश्लोकः। आचार्य आयुस्सत्त्वबलारोग्य सुखप्रीतिविवर्धनाः रस्याः स्निग्धा स्थिरा हृद्या आहाराः सात्विकप्रियाः। आयुस्सत्त्वबलारोग्य सुखप्रीतिविवर्धनाः इति एक एव शब्दः, समासः। आयुस्सत्त्वबलारोग्य सुखप्रीतिविवर्धनाः एतावत्पर्यन्तं। रस्याः स्निग्धाः स्थिराः हृद्याः आहाराः सात्विकप्रियाः इति पुनः एक एव शब्दः, सात्विकप्रियाः इत्यादि इत्युक्ते सात्विकानां जनानां प्रियाः पदार्थाः इति, प्रियाः पदार्थाः अथवा प्रियाः आहाराः इति। आयुस्सत्त्वबलारोग्य अत्र किम्? आयुश्च आयुः बलं सत्त्वम् आयुश्च सत्त्वं च बलं च आरोग्यं च सुखं च प्रीतिश्च आयुस्सत्त्वबलारोग्य सुखप्रीतयः इति। तेषां विवर्धनाः, तेषां सर्वेषामपि विवर्धनाः, अर्थात् एतेषाम् आहाराणां स्वीकारेण किं भवति इत्युक्ते आयुर्विवर्धनं भवति। एवमेव सत्त्वस्य विवर्धनं भवति, बलस्य विवर्धनं भवति, एवमेव आरोग्यस्य विवर्धनं भवति, सुखस्य विवर्धनं प्रीतिविवर्धनं भवति इत्येवं सर्वत्र स्वीकरणीयम्। इदानीम् अर्थः कः इति
किञ्चित् चिन्तयामः। आयुः आयुशब्दस्य चिरं जीवनम् इति शङ्कराचार्याः वदन्ति। चिरजीवनम् अर्थात् लाङ्ग् लैफ् इति आङ्ग्लभाषायां वदामः खलु। चिरजीवनं चिरजीवनं सर्वैः अपेक्षितं खलु। चिरजीवनं कस्मात् कारणात् अपेक्षितम् इत्युक्ते केचन जनाः धनसम्पादनं कुर्वन्ति, परन्तु अस्माकं सिद्धान्तानुसारेण पुरुषार्थसाधनं खलु। शरीरम् आद्यं खलु धर्मसाधनम् इति वदामः। शरीरम् आद्यं खलु धर्मसाधनम्। यदि शरीरं वर्तते चेदेव सुष्ठु शरीरं सुष्ठु आरोग्य रूपेण वर्तते चेद् एव वयं पुरुषार्थं साधयितुं शक्नुमः। पुरुषार्थम् इत्युक्ते धर्म अर्थ काम मोक्ष इति। धर्मार्थकामाः पूर्वे वयसि भवन्ति। मुमुक्षूणां विषये पूर्वे वयसि अपि मुमुक्षवः भवन्ति केचन, वार्धके मुमुक्षवः भवन्ति अन्ये जनाः। ये जनाः पूर्वसुकृत फलेन फलेन मोक्षमार्गे इत्युक्ते साधनमार्गे आगच्छन्ति। तेषां प्रकृतिः स्वभावः कीदृशः भवति। तेषां सत्त्वस्य विवर्धनम् अपेक्षितमस्ति। आयोः विवर्धनमपि अपेक्षितमस्ति। आयुः यदा वर्तते चेदेव तत्र शास्त्रस्य अध्ययनं कर्तुं शक्नुमः, विषयान् ज्ञातुं शक्नुमः, अस्माकं साधनमार्गे अग्रे गन्तुं शक्नुमः। इत्येवम् आयुः सर्वैरपि अपेक्षितमस्ति। चिरजीवनं सर्वपुरुषार्थसाधनम् इति। सत्त्वं सत्त्वशब्दस्य अर्थः कः? सत्त्वशब्दस्य अन्तःकरणमिति। पूर्वमपि अन्यस्मिन् श्लोके सत्त्वात् सञ्जायते ज्ञानम् इति पूर्वम् अस्माभिः दृष्टं। सत्त्वात् सञ्जायते ज्ञानम् इति। सत्त्वम् इत्युक्ते सत्त्वगुणः इत्यपि वक्तुं शक्नुमः, परन्तु अत्र अस्मिन् सन्दर्भे अन्तःकरणम् इति ज्ञातव्यमस्ति। अन्तःकरणं सत्त्वं शङ्कराचार्यः चित्तधैर्यम् इति वदन्ति। चित्तस्य धैर्यं सत्त्वम् इत्युक्ते न केवलम् अन्तःकरणम् इत्युक्ते अन्तःकरणे एव अस्माकं खलु अस्माकं बुद्धिः मनः चित्तं मनोबुद्धि अहङ्कारचित्तानि सर्वाण्यपि मिलित्वा अन्तःकरणमिति वदामः। सर्वाणि मिलित्वा अन्तःकरणमिति शब्दः खलु। अत्र बुद्धेः धैर्यं चित्तस्य धैर्यं भवति इति। अनन्तरं च बलम् इत्युक्ते शरीरस्य सामर्थ्यं। बलं यद् अन्नं वयं खादामः तेन अन्नेन एव अस्माकं बलं वर्धते खलु। एवं शरीरसामर्थ्यम्। आरोग्यम् इत्युक्ते रोगस्य अभावः। आरोग्यमिति सामान्यतया वयं किं स्वीकुर्मः? हेल्त् इति स्वीकुर्मः। रोगस्य अभावः एव आरोग्यं। नीरोगता इत्यपि वदन्ति। नीरोगता इत्युक्ते निर्गतः रोगः यस्मादिति नीरोगः। तस्य भावः नीरोगता इत्येव। एवं रोगस्य अभावः। एवं सुखप्रीतिविवर्धनाः। अत्र सत्त्वविषये एकः विषयः वक्तव्यः आसीत्। सत्त्वम् इत्युक्ते अन्तःकरणं खलु। अन्तःकरणस्य वर्धनम् अन्तःकरणस्य निर्माणं कथं भवति इत्युक्ते छान्दोग्योपनिषदि एकं वाक्यं वर्तते। अन्नमयं हि सोऽम्यमनः इति। अन्नमयं हि सोऽम्यमनः इति। अर्थात् अन्नं यत् अन्नम् अस्माकं भवति तदनुसारेण एव अस्माकं बुद्धिः अपि निर्मिता भवति इति। यदि सात्विकं भोजनं कुर्मः अस्माकम् अन्तःकरणमपि सात्विकं भवति। राजसम् अन्नं स्वीकुर्मः तदनुसारेण एव राजसं भवति इत्येवम्। अन्नमयम् इत्युक्ते अत्र प्राचुर्यार्थेन विकारार्थे मयट् शब्दस्य अत्र विकारार्थः। अन्नं सर्वमपि अन्तःकरणे तिष्ठति इति न, परन्तु अन्नस्य विकाररूपेण एव मनः निर्मीयते इत्येव। एवम् अन्नानुसारेण एव अस्माकं बुद्धिः अपि भवति। सात्विक आहारस्य स्वीकारेण सात्विकी बुद्धिः भवति। राजस आहारस्य स्वीकारेण राजसी बुद्धिः भवति इत्येवम् अवगन्तव्यम्। आयुः सत्त्व बल आरोग्यं रोगाभावः। केचन आहाराः सन्ति तेषां स्वीकारेण रुग्णः भवामः वयं। यथा ऐस् क्रीम् इत्यादिकम्। ऐस् क्रीम् यदि सर्वदा ऐस् क्रीम् इत्यादि स्वीकुर्मः तदा खासरोगः इत्यादि रोगाः आगच्छन्ति। एवम् अनेके पदार्थाः सन्ति वयं जानीमः। एवं सुखप्रीतिविवर्धनाः। सुखं शब्दस्य अर्थः कः?
सुखम् इत्युक्ते खम् इत्युक्ते इन्द्रियं खलु सुखम् इत्युक्ते इन्द्रियाणां प्रीतिकरमिति आह्लादकरः आह्लादं सुखः सुखम् इत्युक्ते अत्र आह्लादः इत्युक्तं शङ्कराचार्याः किं वदन्ति शङ्कराचार्याः प्रायः अस्मिन् विषये किमपि न उक्तवन्तः सुखं प्रीतिश्च प्रीतिश्च शङ्कराचार्याः किमपि न उक्तवन्तः परन्तु मधुसूदनसरस्वत्याः व्याख्यायां तत्र सुखं किम् उक्तम् आरोग्यं व्याध्यभावः सुखविषये किमपि न उक्तम् प्रीतिः प्रीतिविषये किञ्चित् लिखितं प्रीतिविषये भोजनानन्तर आह्लादः तृप्तिः इति मधुसूदनाचार्यैः लिखितं भोजनानन्तर आह्लादः तृप्तिः प्रीतिः इति भोजनानन्तरम् अस्माकं तृप्तिर्भवति खलु ओ तृप्ताः वयमिदानीं तृप्ताः स्मः इति वदामः सुखप्रीति विवर्धनाः विवर्धनाः इत्युक्ते विशेषेण वर्धयन्ति इति एते सर्वे आहाराः विशेषेण वर्धयन्ति वृद्धिहेतवः इति विशेषेण वृद्धिकराः विशेषेण वृद्धिकराः आयुर्वृद्धिः सत्त्ववृद्धिः बलस्य वृद्धिः आरोग्यवृद्धिः इत्येवम् अत्र स्वीकरणीयम् कीदृश के ते आहाराः इति इदानीं वक्ष्यते अनन्तरवाक्यं पादे के ते आहाराः रस्याः स्निग्धाः स्थिराः हृद्याः इति चतुर्विधाः तत्र उक्ताः रस्याः रस्याः इत्युक्ते रसशब्दस्य अर्थं वयं जानीमः ज्यूस् इति रस्याः इत्युक्ते यस्मिन् पदार्थे रसः भवति ते रस्याः इति अर्थात् रसयुक्ताः रसोपेताः इति उदाहरणतया पायसादीनि पायसादीनि एवं पायसम् इति स्वीकुर्मः सूप् इत्यादीनि वा तानि सर्वाण्यपि रस्याः इति सूप् इत्यादिषु तत्र कटु आम्ल लवण इत्यादि पदार्थानामपि मेलनं भवति परन्तु अत्र सात्विकः रसः अत्र स्वीकरणीयः स्निग्धाः स्निग्धाः इत्युक्ते स्नेहेन युक्ताः स्नेहेन युक्तं स्निग्धमिति स्नेहः स्नेहः इत्युक्ते आयिल् खलु स्नेहः इत्युक्ते घी घृतम् इत्यपि अर्थः वर्तते स्नेहशब्दस्य घृतम् इत्यपि घृतेन वर्धते बुद्धिः इत्यपि कश्चित् श्लोकः वर्तते घृतेन वर्धते बुद्धिः क्षीरेण आयुष्यवर्धनम् इति कश्चित् किमपि वाक्यं वर्तते क्षीरेण आयुष्यवर्धनं क्षीरमपि रस्य रस्य पदार्थेषु तदपि आगच्छति स्निग्धाः स्निग्धेषु अपि घृतम् आगच्छति क्षीरमपि आगच्छति स्निग्धाः स्नेहेन युक्ताः घृतं क्षीरम् इत्यादि इत्यादि पदार्थाः रस्याः स्निग्धाः स्थिराः स्थिराः इत्युक्ते चिरकालस्थायिनः इति वदन्ति शङ्कराचार्याणां भाष्ये चिरकालस्थायिनः इति स्निग्धाः स्निग्धाः स्नेहवन्तः स्थिराः चिरकालस्थायिनः देहे चिरकालस्थायिनः इत्युक्ते जीर्णं न भवति इति न जीर्णं भवति एव परन्तु तस्य प्रभावः चिरकालस्थायी भवति इति यद् अन्नं वयं खादामः यत् पदार्थं वयं स्वीकुर्मः तत् स्थिररूपेण वर्तते जीर्णं न भवति इति न स्थिराः इत्युक्ते स्थैर्यं ददाति स्थैर्यं ददाति इत्युक्ते किं तस्य अन्नस्य स्वीकारेण किं भवति स्थैर्यम् इत्युक्ते एण्ड्यूरेन्स् इति स्थैर्यम् इत्युक्ते स्थिरस्य भावः स्थैर्यं खलु स्थिराः इत्युक्ते एण्ड्यूरेन्स् केचित् जनाः बलाढ्याः भवन्ति परन्तु एण्ड्यूरेन्स् न भवति सैन्स् अपि वदति नान् वेजिटेरियन्स् ये भवन्ति तेषु एण्ड्यूरेन्स् न भवति इति वेजिटेरियन्स् ये भवन्ति शाकाहारिणः ये भवन्ति ते तेषाम् एण्ड्यूरेन्स् स्थैर्यं वर्तते इत्यपि वदन्ति केचन जनाः अङ्गीकुर्वन्ति केचन न अङ्गीकुर्वन्ति परन्तु सैन्टिफिकलि आल्सो एतद् उक्तमस्ति स्थिराः इत्युक्ते शरीर उपकारहेतवः इति अन्यस्यां व्याख्यायाम् अस्ति शरीर उपकारहेतुः भवति इति स्थिराः हृद्याः हृद्याः इत्युक्ते हृदयङ्गमाः हृद्यं सङ्गीतम् इत्यादिकं हृद्यम् इत्युक्ते सर्वत्रापि न केवलं भोजनस्य विषये अपि तु सर्वस्य यदा वयं किमपि उत्तमं गीतं शृणुमः हृद्यं सङ्गीतम् इति वदामः एवमेव हृद्यं नाट्यम् इत्यपि यद्यत् आह्लादकरं भवति तत् हृदयङ्गमं भवति हृदयङ्गमम् इत्युक्ते हृदयं गमम् इति शब्दस्य हृदयं प्रति गच्छति इति वा हृदयं तत्र गच्छति इति वा सम्यक् ज्ञातव्यः हृदयङ्गमम् हृदयं प्रविशति इति वा किमपि
हृदयङ्गमम् इत्युक्ते इट् अट्राक्ट्स् द हार्ट् इति। हृदयङ्गमाः आह्लादकराः स्थिराः हृद्याः। अत्र केचित् अत्र व्याख्या किं लिखितम् इत्युक्ते दुर्गन्ध अशुचित्वादिदोषरहिताः इति। यदि तत्र भोजने दुर्गन्धं वर्तते, हृद्यं न भवति, अस्माकं मनः तत्र न गच्छति एव, अस्माकं मनः हृदयं तत्र न गच्छति एव। एवं दुर्गन्धरहिताः अशुचित्वादिदोषरहिताः। अशुचित्वं तत्र अशुचि किञ्चित् मलिनपात्रे तत्र परिवेशितमस्ति, मलिनपात्रे स्थापितमस्ति, एवं भवति चेत् अशुचिः खलु, तत्र सर्वत्र अशुचिः। यः कश्चित् पाचकः वर्तते, पाचकः अपि अशुचिः वर्तते। एवं अशुचिवातावरणं तत्र सर्वत्र दृश्यते चेत् तदपि हृद्यं न भवति, तत् भोजनं हृद्यं न भवति। अत्र सात्विकाः कीदृशं भोजनं स्वीकुर्वन्ति इत्युक्ते रस्याः स्निग्धाः स्थिराः हृद्याः एते आहाराः सात्विकप्रियाः इत्युक्ते सात्विकानां सत्त्वगुणोपेतानां जनानां। सात्विकप्रियाः इत्युक्ते सत्त्वगुणोपेतानाम् अथवा अर्थात् सत्त्वगुणयुक्तानां सत्त्वगुणसम्पन्नानाम् इति, सत्त्वगुणसम्पन्नानां जनानां प्रियकरः आहारः अथवा प्रियकराः आहाराः इति। अत्र एकः विषयः अस्माभिः ज्ञातव्यः। तत्र न केवलम् आहारस्य विषये परन्तु भोक्तुः विषये अपि अत्र उक्तं। न केवलं भोजनस्य विषये अपि तु भोक्तुः विषये अपि तत्र उक्तमस्ति। एते सर्वे आहाराः अपि सात्विकप्रियाः इत्युक्ते सात्विकजनानां विषये एतदुक्तं। तेषां गुणः एवं भवति। ते किं कुर्वन्ति, आहारस्य परिणामं ज्ञात्वा खादन्ति इति। आहारस्य परिणामं ज्ञात्वा अन्ये जनाः परिणामं न गणयन्ति। रजोगुणोपेताः तमोगुणोपेताः आहारस्य गुणं न गणयन्ति। ते तूष्णीं खादन्ति। परन्तु अत्र आहारस्य परिणामं ज्ञात्वा एतत् किं भवति, आयुर्वर्धनमस्ति, एतत् सत्त्ववर्धनमस्ति, एतत् अन्नं बलवर्धनमस्ति, एतत् आरोग्यवर्धनमस्ति इति ज्ञात्वा। अर्थात् तत्र आयुर्वेदशास्त्रे यदि उक्तं तत् धर्मशास्त्रेण अपि सम्बद्धमिति ज्ञातव्यम् इदानीम्। आयुर्वेदशास्त्रे यदुक्तम्, आयुर्वेदशास्त्रं किं वदति, तत्रापि सात्विकाः आहाराः के राजसाः आहारः के इति तत्र वर्गीकरणं कृतं खलु। एवं धर्मशास्त्रसम्बद्धमपि तत्र दृश्यते। आयुर्वेदः धर्मशास्त्रं द्वयोः अपि सम्बन्धः वर्तते। अत्र मुमुक्षूणां विषये वा अन्य सर्वेषां विषये अपि। मुख्यतः मुमुक्षुणा एतत् ज्ञातव्यं। साधकैः किं ज्ञातव्यम् इत्युक्ते सत्त्वगुणस्य वर्धनार्थम्, अन्तःकरणस्य स्थैर्यार्थं, सत्त्वगुणस्य विवर्धनार्थम्, आरोग्यस्य विवर्धनार्थं, सुखस्य विवर्धनार्थं कीदृशः आहारः अस्माभिः स्वीकरणीयः इति अस्माभिः इत्युक्ते साधकैः सर्वैरपि, मुमुक्षुभिः सर्वैरपि एतत् चिन्तनीयम् इति अत्र विषयः। आहारशुद्धौ सत्त्वशुद्धिः इति व्याख्याकारः कश्चित् किं तत्र छान्दोग्योपनिषद्वाक्यं तत्र उदाहरणरूपेण दत्तवान्। आहारशुद्धौ सत्त्वशुद्धिः इति तत्र एकं वाक्यं वर्तते छान्दोग्योपनिषदि। आहारशुद्धौ इत्युक्ते आहारः यदि उत्तमः भवति, शुद्धिः इत्युक्ते एते सर्वे अपि शुद्धः आहारः इत्युक्ते रस्याः स्निग्धाः स्थिराः हृद्याः इत्यादि सर्वे अपि आहारशुद्धि। अत्र आहारशुद्धौ सत्त्वशुद्धिः, सत्त्व इत्युक्ते अन्तःकरणस्य शुद्धिः भवति। अनन्तरं च सत्त्वशुद्धौ किं भवति, आहारशुद्धौ सत्त्वशुद्धिः, सत्त्वशुद्धौ ध्रुवा स्मृतिः इति। यदि अन्तःकरणं सम्यक् वर्तते चेत् अस्माकं स्मृतिः अपि ध्रुवा वर्तते। ध्रुवा इत्युक्ते फर्म् इति। यदि अन्नं न भवति चेत् अन्नम् इत्युक्ते हृद्यम् अन्नं वा रस्यम् अन्नं स्निग्धम् अन्नं वा न भवति चेत् अस्माकं बुद्धिः अपि विकलत्वं गच्छति। अस्माकं बुद्धेः अपि वैकल्यं भवति इति अत्र विषयः। अत्र मुमुक्षुणा एतत् ज्ञातव्यम्। धर्मशास्त्रे यत् अपेक्षितमस्ति तद् आयुर्वेदशास्त्रस्य साहाय्येन अपि वयं साधितुं शक्नुमः इति। आयुर्वेदशास्त्रविषये किञ्चिदिव ज्ञात्वा एतान् विषयान् ज्ञातुं शक्नुमः इति।
एवं यदा इदानीन्तनाः किं कुर्वन्ति, मादकद्रव्याणि स्वीकुर्वन्ति, मादकद्रव्याणां स्वीकारेण किं भवति, सत्त्वस्य नाशः एव भवति खलु, अन्तःकरणस्य नाशः एव भवति, अन्तःकरणस्य नाशः भवति, बुद्धेः मालिन्यं भवति, बुद्धेः नाशः अपि भवति, स्मृतेः अपि नाशः भवति इत्यादि सर्वाणि भवन्ति। अतः रस्याः स्निग्धाः स्थिराः हृद्याः आहाराः सात्विकप्रियाः इति यदा श्रीकृष्णेन उक्तं तदा न केवलं भोजनस्य विषये अपि तु भोक्तुः स्वभावः अपि तत्र वर्णितः। सः परिणामं ज्ञात्वा आहारं स्वीकरोति इति। अनन्तरश्लोकं पठतु श्रीनिवास, नवमश्लोकम्। तथैव आचार्य। कट्वं ललवणात्युष्णा तीक्ष्णरूक्षविदाहिनः आहारा राजसस्येष्टा दुःखशोकामयप्रदा। उत्तमम्। कट्वं ललवणात्युष्णतीक्ष्णरूक्षविदाहिनः इत्येतत् सर्वमपि एक एव शब्दः। कट्वं ललवणात्युष्णतीक्ष्णरूक्षविदाहिनः सर्वेपि बहुपद द्वन्द्व। कटु, आम्ल, लवण, अत्युष्ण, तीक्ष्ण, रूक्ष, विदाहिनः इत्यादि सर्वाणि मिलित्वा एतदस्ति। एते आहाराः राजसस्य इष्टाः इत्युक्ते राजसस्य पुरुषस्य अर्थात् रजोगुणोपेतस्य पुरुषस्य इष्टाः भवन्ति इति। राजसस्य मनुष्यस्य इष्टाः भवन्ति, इष्टाः इत्युक्ते प्रीतिकराः भवन्ति। सत्त्वगुणोपेतस्य आहाराः अन्ये सन्ति। इदानीं रजोगुणोपेतस्य आहाराः स कीदृशम् आहारम् इच्छति इत्युक्ते एतान् आहारान् इच्छति। आहार राजसस्य एष्टाः तेषां फलं किम् इत्युक्ते दुःखशोक आमयप्रदाः इति। दुःखशोकामयप्रदाः इति एक एव शब्दः। दुःखञ्च शोकञ्च आमयं च ददति इति। दुःखञ्च शोकञ्च आमयं च ददति इति दुःखशोकामयप्रदाः आहाराः इति। एवं इदानीम् अर्थं पश्यामः। कटुशब्देन आङ्ग्लभाषायां बिट्टर् इति वदामः खलु। यथा निम्बः इति। निम्बः इत्युक्ते नीम् ट्री, नीम् लीफ् वा नीम् आयिल् वा इत्यादि सर्वमपि अत्यन्तं कटु भवति खलु। एवमेव बिट्टर् गार्ड् कारवेल्लम् इति संस्कृतभाषायां वदामः। कारवेल्लं करेला इति हिन्दीभाषायाम् उच्यते। एवं कटुपदार्थाः। आम्ल इत्युक्ते सवर् इति वदामः खलु आङ्ग्लभाषायाम्। एवं यथा जम्बीरः इति उदाहरणं। जम्बीरः इत्युक्ते लेमन्, स्ट्राङ्ग् लेमन्। अत्युष्ण कटु आम्ल लवणम् इत्युक्ते लवणं जानीमः, साल्ट् इति लवणम्। अत्युष्ण इत्युक्ते एक्स्ट्रीम्लि हाट्। अत्युष्ण। अत्र एकः विषयः ज्ञातव्यः। अति इति विशेषणमस्ति खलु। अति प्लस् उष्णम् अत्युष्णम् इति। अति इति विशेषणं सर्वत्र योजनीयमिति। कस्मात् कारणात् इत्युक्ते किञ्चित् लवणम् अस्माकं भोजनपदार्थानां रुच्यर्थम् अपेक्षितं खलु। कदा कदा कटुपदार्थमपि स्वीकुर्मः, कदा कदा आम्लम् इत्युक्ते इम्ली अपि तत्र किञ्चित् अपेक्षितमस्ति। सूपादिषु तत्र किञ्चिदिव आम्लम् अपेक्षितमस्ति, किञ्चिदिव लवणम् अपेक्षितमस्ति, किञ्चिदिव सर्वाणि पदार्थानि अपेक्षितानि सन्ति। पदार्थाः अपेक्षिताः सन्ति। अतः अत्युष्णः, अतिकटु, अति आम्ल, अतिलवणम् इति स्वीकरणीयम्। अतिकटु, अति आम्ल, अतिलवण, अत्युष्ण, अतितीक्ष्ण, अतिरूक्ष, विदाहिनः अतिविदाहिनः इति सर्वत्रापि अति इति विशेषणं सर्वत्र योजनीयमिति। तत्र अत्युष्णं भोजनमपि अत्युष्णं न युक्तमिति। मन्दोष्णम् अन्नं मन्दोष्णं भवितव्यमिति वदन्ति। कोष्णं कवोष्णं मन्दोष्णम् इति अमरकोशे वदन्ति खलु। एवं मन्दोष्णम् इत्युक्ते इट् शुड् बि हाट् बट् नाट् बायिलिङ्ग् हाट् इत्येवम्। अत्युष्णं त्यक्तव्यमिति। अत्युष्णेन किं भवति? मुखादिदाहकम् इत्युक्ते मौत् विल् बि इट् विल् बर्न्। दाहकम् इत्युक्ते बर्निङ्ग् इति। दाहकम् इत्युक्ते दट् विच् बर्न्स् इति। अत्युष्ण। तीक्ष्ण इत्युक्ते
किं तत्र मरीच इति मिर्च् इत्यादिकं मिर्च् एवम् अनन्तरं च रूक्ष इत्युक्ते रोस्ट् आङ्ग्लभाषायां रोस्ट् इति वदामः खलु रूक्ष रोस्ट् इति विस्नेहः इति लिखन्ति आनन्दगिरिव्याख्यायां विस्नेहः इत्युक्ते विगतः स्नेहः अर्थात् आयिल् न किञ्चिदपि नास्ति इति अतिरूक्षः इत्युक्ते आयिल् किञ्चिदपि नास्ति इति स्नेहः अपेक्षितः खलु सर्वत्र भोजनपदार्थेषु स्नेहः अपेक्षितः एव एवं रूक्ष विदाहिनः दाह इत्युक्ते थर्स्ट् इति तेलुगुभाषायां चिन्तयामः वयम् ओ इदानीं दाहः अस्ति इत्युक्ते थर्स्ट् इति चिन्तयामः परन्तु आङ्ग्लभाषायां संस्कृते दाहः इत्युक्ते बर्निङ्ग् इति दाहः इत्युक्ते दहति दाहकः दहति दाहः इति कस्मात् कारणात् वयं वदामः कुतः इत्युक्ते जलस्य अस्वीकरणेन किं भवति तत्र दाहः वर्तते दाहः इत्युक्ते बर्निङ्ग् भवति अत्र एलिमेण्टरी केनाल् मध्ये अत एव वयं कुक्षौ बर्निङ्ग् भवति अत एव दाहः इति वदामः दाहः इत्युक्ते थर्स्ट् इति न पिपासा क्षुत् इत्युक्ते बुभुक्षा बुभुक्षा क्षुत् इत्युक्ते हङ्गर् पिपासा इत्युक्ते थर्स्ट् इति पातुम् इच्छा पिपासा अत्र दाहः इत्युक्ते बर्निङ्ग् इति विदाहिनः अत्यन्तं किं तत्र ज्वलनं भवति अन्तः मस्टर्ड् इत्यादि सर्षपादि इति वदन्ति सर्षपादि मस्टर्ड् इत्यादि वा लशुनं साक्षात् केचन जनाः साक्षात् गार्लिक् स्वीकुर्वन्ति तदपि दाहकं भवति इत्येवं किञ्चिदिव केचित् जनाः गार्लिक् अत्यन्तं त्यजन्ति एव परन्तु केचित् जनाः स्वीकुर्वन्ति परन्तु किञ्चिदेव स्वीकुर्वन्ति न तु साक्षात् स्वीकुर्वन्ति एवं तीक्ष्णरूक्षविदाहिनः आहाराः राजसस्य इष्टाः एते आहाराः राजसस्य इत्युक्ते रजोगुणयुक्तस्य मनुष्यस्य प्रीतिकराः भवन्ति इष्टाः इत्युक्ते प्रीतिकराः भवन्ति एतेषां फलं किं भवति दुःखशोक आमयप्रदाः दुःखशब्दस्य तात्कालिकी पीडा इति आनन्दगिरि व्याख्यायां वर्तते तात्कालिकी पीडा तात्कालिकदुःखं खादनसमये तात्कालिकं दुःखं भवति न केवलं तात्कालिकसमये तत्काल दुःखं परन्तु अनन्तरकाले अपि दुःख केचित् आहाराः भवन्ति शोकमपि ददति केचित् आहाराः शोकमपि यच्छन्ति अर्थात् शोकमित्युक्ते तज्जन्यं दौर्मनस्यम् इत्यपि लिखन्ति तज्जन्यं दौर्मनस्यम् इत्युक्ते बैड माइंड बैड मूड इति दौर्मनस्यं मनसः किञ्चित् किं मनः सौमनस्यम् इत्युक्ते गुड मूड सौमनस्यं दौर्मनस्यम् इत्युक्ते बैड मूड किमपि आहारं स्वीकुर्मः कुत्रचित् भोजनम् अत्यन्तं किं रूक्ष विदाहि तीक्ष्णं भोजनं भवति चेत् तदा किञ्चित् किं भवति तत्र चर्निङ्ग् स्टमक् मध्ये चर्निङ्ग् भवति एवं अनन्तरकाले अपि पीडा भवति न केवलं भोजनसमये अपि तु अनन्तरकाले अपि पीडा भवति दुःखं शोकं तज्जन्यं दौर्मनस्यमिति आमयप्रदाः दुःखञ्च दुःखशोकामयप्रदाः इत्युक्ते दुःखञ्च शोकञ्च आमयञ्च प्रयच्छन्ति एते आहाराः इति एवं दुःखशोक आमयम् इत्युक्ते रोगः रोगमपि प्रयच्छन्ति केचन आहाराः रोगप्रदाः इत्यपि अत्र ज्ञातव्यः परन्तु अयं महाशयः राजसः राजसस्य इष्टाः रजोगुणोपेतः किम् आहारस्य परिणामं न गणयति भोजनानन्तरं किं भवति इति न गणयति परन्तु स्वीकरोति एव अतः साधकैः अथवा मुमुक्षुभिः एतादृशाः आहाराः त्यक्तव्याः इति ज्ञातव्यः एतादृशाः आहाराः एवं विधाः आहाराः परिहरणीयाः इति वयं यद्यपि षड्रसोपेतं भोजनं स्वीकुर्मः वयं षड्रसोपेतं भोजनं भवतु इति वदामः अग्रिम सप्ताहे किं तत्र युगादिः इति तेलुगु राष्ट्रेषु प्रायः कर्णाटके अपि युगादि अथवा उगादि इति वदामः अत्र अर्थात् नूतनसंवत्सरः तस्मिन् दिने किं कुर्मः वयं तत्र किञ्चिदिव निम्ब पुष्पाणि आम्लं किञ्चित् एवमेव साल्ट् अपि लवणं किञ्चित् षड्रसानि तत्र मिलित्वा षड्रसान् तत्र मिलित्वा किञ्चिदिव फलहाररूपेण वयं स्वीकुर्मः फलहार इत्युक्ते न वयं प्रथमं नैवेद्यरूपेण दत्वा अनन्तरं प्रसादरूपेण
स्वीकुर्मः। तत्र कः सन्देशः इत्युक्ते अस्माकं जीवने सर्वे विषयाः षड् यथा प्रकृतौ अथवा सृष्टौ षट् रसाः भवन्ति। अस्माकं जीवने अपि कदाचित् माधुर्यं भवति, कदाचित् किञ्चित् किञ्चित् तीक्ष्णता भवति, कदाचित् रूक्षता भवति, इत्येवं कदाचित् कटुता भवति, इत्येवं सर्वे विविधाः अनुभवाः अस्माकं जीवने भवन्ति इति ज्ञापयितुं स्माल् लेसन् इन् फिलासफि इति ज्ञापयितुं तत्र उगादि तेलुगुभाषायाम् उगादि पच्चडि इति वदामः। कन्नड भाषासु किं वदन्ति अहं न जाने। नार्त् इण्डिया मध्ये अयम् आचारः वर्तते वा न वा इति न जाने, परन्तु तेलुगु राष्ट्रेषु अयम् आचारः वर्तते। षड्रसानां मेलनं तत्र भवति, भगवते निवेद्य अनन्तरं तत् प्रसादरूपेण वयं स्वीकुर्मः इति। एवं परन्तु अत्र किं ज्ञातव्यम् अस्मिन् श्लोके, राजसाः जनाः केवलं जिह्वाचापल्यात् खादन्ति। जिह्वाचापल्यात् तात्कालिक सुखप्राप्त्यर्थं च ते एतादृशान् एतादृशम् अन्नं खादन्ति। अन्नम् इत्युक्ते एतादृशम् आहारं स्वीकुर्वन्ति इति तत्र ज्ञातव्यं। परिणामं न चिन्तयन्ति इति। समयः किञ्चित् वर्तते इति मन्ये। अन्यं श्लोकमपि पश्यामः। श्लोकं पठतु श्रीनिवास। विलम्बेन आरब्धः खलु। ओके। यातयामं गतरसं पूतिपर्युषितं च यत् युच्छिष्टमपि चामेध्यं भोजनं तामसप्रियम्। यातयामम् एकः शब्दः। यातः यामः। यातः यामः यस्य अन्नस्य अन्नं पक्तं भवति। पक्वानन्तरं यामः। यामः इत्युक्ते 3 hour पीरियड् इति वदामः खलु, 3 hours। यातम् इत्युक्ते गतमिति। गतः यातयामः इति। यातयामं गतरसं। गतं रसं यस्मात् इति। गतः न गतं रसं न गतः रसः यस्मात् इति। रसः इति पुंलिङ्गशब्दः खलु। गतः रसः यस्मात् अथवा रसवियुक्तमिति। पूति पर्युषितं च यत् उच्छिष्टम् अपि च अमेध्यं भोजनं तामसप्रियं। तामसप्रियमिति एक एव शब्दः। तामसानां जनानां प्रियं भोजनम् इति। भोजनम् एतत् भोजनं तामसानां जनानां प्रियम्। अत्र अन्नस्य गुणमपि न वर्णितं। पूर्वश्लोकेषु पूर्वश्लोकयोः अन्नस्य गुणं वर्णितं। रसः स्निग्धः स्थिरः हृद्याः इति अन्नस्य गुणं प्रथमं वर्णितम्। अनन्तरं च दुःखशोकामयप्रदाः इति राजसानां विषये वर्णितम्। अत्र तामसानां विषये अन्नस्य गुणवर्णनमपि न कृतम्। अर्थात् यत्किञ्चित् भवतु, अयं महाशयः खादति इति। यातयामं भवतु, गतरसं भवतु, पूति पर्युषितं दुर्गन्धयुक्तं भवतु, पर्युषितं पूर्वस्मिन् दिने तत्र पक्तमासीत् परन्तु इदानीं खादति। परन्तु सर्वत्र इदानीन्तनकाले सर्वत्र यदि वयम् अमेरिका इत्यादि देशेषु गच्छामः चेत् एकसप्ताहपर्यन्तं ते तत्र साम्बार् इत्यादिकं तत्र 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 पक्वानन्तरं पचनानन्तरं तत्र फ्रिड्ज् मध्ये स्थापयन्ति। यदपेक्षितं तत् स्वीकृत्य किञ्चित् उष्णीकृत्य खादन्ति। एवं कुर्वन्ति। परन्तु तदपि विषमेव भवति इति मन्ये। तदपि गतरसं भवति, विषयुक्तमेव, विषसमानं विषसदृशमेव भवति इति मन्ये। परन्तु पूर्वस्मिन् काले फ्रिड्ज् इत्यादयः न आसन् खलु। यत् त्याज्यं भोजनं वर्तते तदपि अयं तामसः जनः खादति इति। मूढः तामसजनः इति। यातयामं शङ्कराचार्याणां भाष्ये मन्दपक्वम् इति लिखन्ति। परन्तु अन्ये सर्वे व्याख्याकाराः पाकानन्तरं घण्टात्रयं यामः याम याम इति खलु। यामात् प्राक् कृतम् इति। यामात् प्राक् कृतं। यातयामम् इत्युक्ते यामात् प्राक् कृतम्। अर्थात् पाकानन्तरं घण्टात्रयम् अनन्तरमिति यातयामः। तत्र किं तत्र भवति इत्युक्ते निर्वीर्यं भवति इति। अन्नं तत् यत् अन्नं पक्तं घण्टात्रयात् प्राक् तत् निर्वीर्यं भवति इति। गतरसं
गतरसम् इत्युक्ते एकस्मिन् पदार्थे कश्चित् रसः वर्तते, किञ्चित् कालमेव तत् सः रसः तिष्ठति। कालानन्तरं यदि कालान्तरे रसस्य रसः क्षीणो भवति इति, रसः क्षीणो भवति, द्रव्यस्वभावः द्रव्यस्वभावः क्षीणो भवति इति। अत्र रसवियुक्तम् इति कामेण्टरि व्याख्यायां गतरसम् इत्युक्ते रसवियुक्तम्। रसान्तरप्राप्तिः इत्यपि केचन जनाः लिखितवन्तः। रसान्तरप्राप्तिः इत्युक्ते उदाहरणतया क्षीरेण यत्किञ्चित् पक्तमिति चिन्तयन्तु। क्षीरम् उपयुज्य अनन्तरकाले किं भवति, तत् आम्लं भवति। क्षीरं बहु कालं तत्र स्थापितं चेत्, फ्रिड्ज् इत्यादिकं मास्तु, बहिः एव स्थापितं चेत् आम्लं भवति। एवमस्ति। अर्थात् रसान्तरप्राप्तिः, गतरसं यत् यः रसः तस्मात् पदार्थात् अपेक्षितः स रसः निर्गतः इत्येवं गतरसमिति। यातयामं गतरसं। पूति, पूति इत्युक्ते दुर्गन्धोपेतं, दुर्गन्धः वर्तते पूति। पर्युषितं चेत्, पर्युषितम् इत्युक्ते रात्र्यन्तरितम् इति लिखन्ति शङ्कराचार्य। रात्र्यन्तरितम् इत्युक्ते पूर्वस्मिन् दिने पक्तं, इदानीं वयं खादामः इति। पर्युषितं पक्वं सत् इत्युक्ते ह्यः पक्वमासीत्, परन्तु इदानीं वयं खादामः, पक्वं सत् रात्र्यन्तरितमिति। पर्युषितं, स्टेल्, आङ्ग्लभाषायां स्टेल् इति वक्तुं शक्नुमः। पूतिशब्दस्य दुर्गन्धि इत्युक्ते किं वक्तव्यं, प्यूट्रिड् इति वदामः, प्यूट्रिड् इति। अथवा पर्युषितं, स्टेल् यत् भवति। उच्छिष्टमपि, उच्छिष्टम् इत्युक्ते उत् शिष्टं, शब्दः खलु। शेषः इत्युक्ते अवशिष्टः इति। अवशिष्टः इत्युक्ते रिमेनिङ्ग्। उत् शिष्टं केचन जनाः भुक्त्वा गतवन्तः। अस्माकं सर्वेषामपि सर्वत्र यदा यदा वयं विवाहादिषु गच्छामः, तत्र यदा वयं किं बफे इति रूपेण स्वीकुर्मः भोजनम्, एवमेव भवति। बफे रूपेण यदा दट् क्यू मध्ये स्थास्यामः, कश्चित् आगच्छति, कश्चित् आगत्य तत्र दर्वीं स्वीकृत्य आहारं परिवेशयति, स्वस्य कृते तत् स्थापयित्वा गच्छति। अन्यः द्वाभ्यां कराभ्यां भुङ्क्ते, द्वाभ्यां कराभ्यां केचन भुञ्जते। तादृशः जनः अपि आगत्य दर्वीं स्वीकृत्य किञ्चित् परिवेषणं कृत्वा गच्छति। तत् स्पष्टतया उच्छिष्टमेव, स्पष्टरूपेण उच्छिष्टमेव। उच्छिष्टमपि च अमेध्यम्। अमेध्यम् इत्युक्ते अयज्ञार्हम् इति। मेध्यम् इत्युक्ते यत् यज्ञाय अर्हं भवति तत् मेध्यम्। यत् अन्नम् अथवा यः आहारः किं यज्ञाय अर्हः भवति, सः आहारः मेध्यः इति। अमेध्यम् इत्युक्ते यज्ञाय अनर्हमिति। अमेध्यम् एवं तादृशं भोजनं तामसप्रियं, तामसानां जनानां प्रियं भवति इति। तत्र त्रयः श्लोकाः आहारविषये उक्ताः। द एथिक्स् आफ् फुड् इति वक्तुं शक्नुमः। कीदृशः आहारः साधकैः स्वीकरणीयः, कीदृशः आहारः साधकैः परिहरणीयः इति तत्र स्वीकरणं तत्र ज्ञातव्यमस्ति। अन्नस्य परिणामं ज्ञात्वा खादनीयमिति। अन्नस्य परिणामं ज्ञात्वा यदि अस्माकं साधना विषये, साधनमार्गे उपयोगी भवति वा न वा इति ज्ञात्वा, रस्याः स्निग्धाः स्थिराः हृदयाः ये भवन्ति, आयुस्सत्त्वबलारोग्य विवर्धनाः ये ये आहाराः भवन्ति, तादृशाः आहाराः एव सात्विकैः जनैः अथवा साधकैः स्वीकरणीयाः, उपादेयाः इति अत्र विषयः। अत्र कश्चित् प्रश्नः वर्तते वा? तामसजनानां विषये अन्यः विषयः अपि, एकं विषयम् उक्तं, कश्चित् विषयः उक्तः। तामसाः जनाः एतदपि न चिन्तयन्ति, इदम् अन्नं न्याययुक्तं वा न वा इति। उच्छिष्टं च अमेध्यं, न्याययुक्तं वा, न्याय्येन उपार्जितं वा न वा इति न चिन्तयन्ति इति एकः विषयः। रुचिकरं वा न वा इत्यपि न चिन्तयन्ति। अशास्त्रविहितम् अन्नमपि खादन्ति, सर्वमपि खादन्ति इति। एते किमपि न चिन्तयन्ति, केवलं पशुवत् खादन्ति इति तत्र एकस्यां व्याख्यायां वर्तते। तत्र हिन्दी व्याख्यायां वर्तते। हिन्दी व्याख्या इत्युक्ते गीता प्रेस् व्याख्यायां वर्तते एव।
प्रश्नः नास्ति आचार्य। प्रश्नः धन्यवादः। नास्ति। तर्हि इदानीं विरमामः। हरिः ओं तत्सत्।